ॐ देवी उवाच। नमोऽस्तु देवी वाराही जयैकरस्वरूपिणी। जपित्वा भूमिरूपेण नमो भगवति प्रिये। जयक्रोटास्तु वाराहि देवि त्वां च नमाम्यहम्। जयवाराही विश्वेशि मुख्यवाराहि ते नमः। मुख्यवाराही वन्दे त्वाम् अन्धे अन्दिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्पनकरी नमः। नमस्तम्पिनी स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्दे रुन्दिनी वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वोः स्तम्भकरीं वन्दे सिद्धस्तम्भिनि ते नमः। चक्षुस्तम्पिनी त्वां मुख्यस्तम्पिनि ते नमो नमः। जगत्स्तम्पिनि वन्दे नमः। द्वां जिह्वा स्तम्पनकारिणी। स्तम्पनं गुरुशत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरुते योग्नौ वाचास्मके नमः। चतुष्टयरूपे त्वां शरणं सर्वदा भजे। हेमात्मके पट्रूपणे जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराहि जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। इदम् आद्याननास्तोत्रं सर्वपापविनाशनं पठेत्यः सर्वथा भक्त्या पातकैर्मुच्यते ततः। लभन्ते च शत्रवो नाशं दुःखरोगं च मृत्यवः। महादायुष्यमाप्नोति अलक्ष्मीर्नाचमाप्नुयात्। न भयं विद्यते क्वापि सर्वथा विजयो भवेत्। अभीष्टार्थान् लभेत् सर्वान् शरीरिनात्र संशयः।